वयसे सुनवामसो ममराति यतो निदहाति वेदः स नः पर्षदति दुर्गाणि विश्वानावेव सिन्धुम् दुरितात्यग्निः तामग्निवर्णान् तपसा ज्वलन्तीम् वैरोचनीम् कर्मफलेषु जुष्टाम् दुर्गाम् देवीगुम् शरणमहम् प्रपद्ये सुतरसि तरसे नमः अग्ने त्वम् पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा पूश्च पृथ्वी बहुला न उर्वी भवातोकायतनयाय शय्योः विश्वानि नो दुर्गः जातवेदः सिन्धुम् न नावातुरिताति पर्षि अग्ने अत्रिवन्मनसा गृणानोऽस्माकम् बोध्यविता तनूनाम् पृतनाजितगुम् सहमानमुग्रमग्निगुम् हुवेम परमा श्री दुर्गादेव्यै देवताः पर्यन्तां नमः छोड़ो सत्याः सन्तु यजमानस्य कामाः